त्रिनेत्रक्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिजाग्ने बिल्वपत्रैश्च विचित्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे पृच्छन्ते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातुजापये सोमयज्ञा महापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजते शतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् लग्नासनसु उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य दर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाचकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाचकसम्पूर्णम्। ಈಗ ಎಲ್ಲರೂ ಎದ್ದು ನಿಂತು